चमकप्रश्नः। ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः धूम्नेर्वाजे विरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धितिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपानश्च मे व्यानश्च मे सुश्च मे चित्तं च मे आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परुगुंषि च मे शरीराणि च मे ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनियश्मानं च मे सुक्तं च मे सुकृतं च मे वित्तं च मे भेदं च मे भूतं च मे भविष्यश्च मे सुगं च मे सुपथं च मे रिद्धं च मे रिद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शं च मे मयश्च मे प्रियं च मेऽनुकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे शुश्च मे प्रसुश्च मे शिरं च मे लयश्च मे ऋतं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे अभयं च मे सुगं च मे शयनं च मे सुषा च मे सुदिनं च मे ऊर्क् च मे शुण्डृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे स्वग्धिश्च मे सपिधिश्च मे कृषिश्च मे वृष्टिश्च मे जेत्रं च मौद्भिदं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे कुयवाश्च मे अन्नं च मे क्षुश्च मे बृहयश्च मे यवाश्च मे माशश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामकाश्च मे निवराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुधश्च म औषधयश्च मे कृष्टपच्यं च मे कृष्टपच्यं च मे ग्राम्याश्च मे पशवारण्यश्च यज्ञेन कल्पताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे दोश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मे उपगंशुश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रवरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थि च म
अग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वनरश्च मे ऋतुग्रहाश्च मे अतिग्रहायाश्च मे इन्द्रघ्नश्च मे वैश्वदेवश्च मे मरुद्वतीयश्च मे महेन्द्रश्च आदित्यश्च मे सावित्रश्च मे सरस्वतश्च मे पोष्णश्च मे पात्निवतश्च मे हरियोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृचश्च मे चमसाश्च मे ग्रवणाश्च मे स्वरश्च पर्वाश्च मे अध्विष्वणे च मे द्रोणकलशश्च मे वायव्यानि च मे पुतभृच्च मे अघवनीयश्च अग्निध्रं च मे हविर्धानं च मे गृहश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे बभृधश्च मे स्वगकरश्च मे अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दीतिश्च मे दोश्च मे शक्वरिङ्गुल्यो दिशश्च मे यज्ञेन कल्पतां मृत मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे घृतश्च मे व्रतं च मे होरात्रयोर्वृष्ट्या बृहद्रन्धरे च मे यज्ञेन कल्पताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवि च मे दित्यवाट् च मे दित्यो हि च मे पञ्चविश्च मे पञ्चावि च मे त्रिवथस्थश्च मे त्रिवथस्था च मे तुर्यवाट् च मे तुर्यो हि च मे पष्टवाट् च मे पष्ट्यो हि च मा उक्षा च मे वशा च मरिषभश्च मे वेहच्च मे नामाञ्च मे धेनुश्च मे आयुर्यज्ञेऽनुकल्पतां प्राणो यज्ञेऽनुकल्पतामपानो यज्ञेऽनुकल्पतां व्यानो यज्ञेऽनुकल्पतां चक्षुर्यज्ञेऽनुकल्पतां श्रोत्रं यज्ञेऽनुकल्पतां मनो यज्ञेऽनुकल्पतां वाग्यज्ञेऽनुकल्पताम् आत्मा यज्ञेऽनुकल्पतां यज्ञो यज्ञेऽनुकल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकाविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्त्रश्च मेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे अष्टाचत्वारिंशश्च मे वाजश्च प्रसवश्च पिजश्च क्रतुश्च सुवश्च मूर्धा च व्याष्णीयाश्चान्त्या यनश्चान्त्यश्च भुवनश्च भुवनश्च अधिपतिश्च ॐ ईरादेवहुर्मनुर्यज्ञनि बृहस्पतिरुकथामदानि शगंसेषद्विश्वे देवः सुप्तवाचः पृथिवी मातर्मम हिगुंस्तिर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्य वाचमुदासं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देववन्तु शोभायै पितरो न मदन्तु ॐ शान्तिः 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 ॐ हरिः ॐ तत्सत् इति श्रीकृष्णयजुर्वेदे तत्त्वसंहितायां चतुर्थखण्डे सप्तमं प्रपाठकः श्रीरुद्रा